Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Om. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahmavidvaram Sadgurum Brahmavidvaram Yoantah Pravishya Mama Vacham Imam Prasuttam Sanjeevayat Shakti Dharasvadhamna अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां Mahapatatanasanam. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are still in Balakanda with our 2 months and all breaks we are coming. Hopefully, Bhagwan assists us and not put us on a long breaks and give us the continuity so that we hit the completion. Let's get into directly the topic. We have finished 67 sargas of Balakanda. We have to start with 68 today. Okay. In 68 sarga, we are going to see reaching Ayodhya, the counselors of Janaka tell Dasharatha how Ram broke the bow of Lord Shiv and in Janaka's custody and won the hand of his daughter and conveyed to him their master's invitation for wedding, on which Dasharatha makes up his mind in consultation with Vasishtha to depart for Mithila at an early date. So this is the topic where we will pick up our. Please raise your hands, those who want to volunteer. Let's do. We had a beautiful Mahabharat session. We completed 4 chapters today. Left, right, center we went on. Lataji was chanted so well and Lataji was also. Today I call Lataji is not joining. Good. Please, Samini, I see 3 hands only, I see. Okay, then accordingly I will divide it. Anybody wants to chant, raise hands now. So there are 4 hands too. Okay, so accordingly then I will. Let's start. Janakena samadishtaha जनकेन समादिष्टाः utaste klantavahanaha दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिता मार्गे त्रिरात्रमुषिता मार्गे ते योध्यां प्राविशन् पुरीम् ते योध्यां प्राविशन् पुरीम् ये राजवचनात् गत्वा ते राजवचनात् गत्वा राजवेश्म प्रवेशिताः
राजवेश्मप्रवेशिताः ददृशुर्देव सङ्काशम् सदृशुर्देव सङ्काशम् वृद्धं दशरथं नृपम् वृद्धं दशरथं नृपम् बद्धाञ्जलिपुटाः सर्वे बद्धाञ्जलिपुटाः सर्वे पूता विगतसाध्वसाः दूता विगतसाध्वसाः राजानं प्रश्रितं वाक्यम् राजानं प्रश्रितं वाक्यम् अब्रुवन्मधुराक्षरम् अब्रुवन्मधुराक्षरम् मैथिलो जनको राजा मैथिलो जनको राजा साग्निहोत्र पुरस्कृतः साग्निहोत्र पुरस्कृतः मुहुर् अह मुहुर्मुहुर्मधुरयः मुहुर्मुहुर्मधुरया मुहुर्मुहुर्मधुरया स्नेहसंरक्तया गिरा स्नेहसंरक्तया गिरा कुशलं चाव्ययं चैव कुशलं चाव्ययं चैव सोपाध्याय पुरोहितम् सोपाध्याय पुरोहितम् जनकस्त्वा महाराज जनकस्त्वां महाराज पृच्छते स पुरःसरम् पृच्छते स पुरःसरम् पृष्ट्वा कुशलमव्यग्रम् पृष्ट्वा कुशलमव्यग्रम् वैदेहो मिथिलाधिपः वैदेहो मिथिलाधिपः कौशिकानुमते वाक्यम् कौशिकानुमते वाक्यम् भवन्तमिदमब्रवीत् भवन्तमिदमब्रवीत् पूर्वं प्रतिज्ञा विदिता पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का ममात्मजा वीर्यशुल्का ममात्मजा राजानश्च कृतामर्षा राजानश्च कृतामर्षा निर्वीर्या विमुखीकृताः निर्वीर्या विमुखीकृताः इयं मम सुता राजन् सेयं मम सुता राजन् विश्वामित्रपुरस्कृतैः विश्वामित्रपुरस्कृतैः यदृच्छया गतैराजन् यदृच्छया गतैराजन् निर्जिता तव पुत्रकैः निर्जिता तव पुत्रकैः तच्च रत्नं धनुर्दिव्यम् तच्च रत्नं धनुर्दिव्यम् मध्ये भग्नं महात्मना मध्ये भग्नं महात्मना रामेण हि महाबाहो रामेण हि महाबाहो महत्याञ्जनसंसदि महत्याञ्जनसंसदि अस्मै देया मया सीता अस्मै देया मया सीता वीर्यशुल्का महात्मने वीर्यशुल्का महात्मने प्रतिज्ञान्तर्तुमिच्छामि प्रतिज्ञां तर्तुमिच्छामि तदनुज्ञातुमर्हसि तदनुज्ञातुमर्हसि हम्म। जनकेन समादिष्टाः दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिता मार्गे ते योध्यां प्रविशन् पुरीं ते राजवचनात् गत्वा राजवेश्मप्रविशिताः तदृशुर्देव सङ्काशम् वृद्धं दशरथं नृपम् बद्धञ्जलिपुटाः सर्वे दूता विगतसाध्वसाः
राजानं प्रसृतं वाक्यम् अब्रुवन् मधुराक्षरम् मैथिलो जनको राजा साग्निहोत्र पुरस्मृतः मुहुर्मुहुर्मधुरया स्नेह संरक्तया गिरा कुशलं चाव्ययं चैव सोपाध्याय पुरोहितं जनकस्त्वां महाराज पृच्छते स पुरस्सरम् पृष्ट्वा कुशलमव्यग्रं वैदेहो मिथिलाधिपः कौशिकानुमते वाक्यं भवन्तमिदमब्रवीत् पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का ममात्मजा राजानश्च कृतामर्षा निर्वीर्या विमुखीकृताः तेयं मम सुता राजन् विश्वामित्रपुरस्कृतैः यदृच्छाय गतैराजन् यदृच्छया गतैराजन् निर्जिता तव पुत्रकैः तच्च रत्नं धनुर्दिव्यं मध्ये भग्नं महात्मना रामेण हि महाबाहो महत्याञ्जन संसदि अस्मै देया मया सीता वीर्यशुल्का महात्मने प्रतिज्ञान्तर्तुमिच्छामि तदनुज्ञातुमर्हसि. Thank you, Lalitama. Commanded by Janaka, the aforesaid counselors sent as envoys halted for 3 days on the way, their horses being exhausted, and they then entered the city of Ayodhya. Proceeding to the royal palace, they were ushered into the court under orders of the king, and behind there raged King Dasharatha, who looked like a god. All the envoys, whose feeling of awe had altogether disappeared, thanks to the benign look and amiable disposition of Dasharatha, made the following polite and sweetly worded submission to the king. With the sacred fire placed before him and in a polite language, imbued with affection, O monarch, King Janaka, the ruler of Mithila, and a source of happiness to his people, has again and again inquired after your undecaying welfare through our mouth, as also after that of your preceptor and family peace, as well as of your attendants. Inquiring after your undisturbed welfare, King Janaka of the Videha dynasty, the ruler of Mithila, has, with his consent of Vishwamitra, son of Kushika, sent you the following message. My pledge that my daughter shall be won only through valor must already be known to you, as also the fact that kings lacking in strength that could enable them to pass the test were repulsed, even though they resented it. This celebrated daughter of mine, O illustrious king, has been decisively won by your beloved and worthy son Sri Rama, who arrived through my good luck at my capital with sage Vishwamitra as his guide. Nay, that superb heavenly bow of Lord Shiva was actually broken at the middle by the high souled Sri Ram in the midst of huge concourse of men, O long armed one. Sita, my daughter, who has thus been won through personal valor, now remains to be given away by me to that exalted soul. By doing so, I seek to redeem my pledge. Be pleased to sanction it. जनकेन समादिष्टा दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिता मार्गे ते योध्यां प्राविशन् पुरीं ते राजवचनात् गत्वा राजवेश्मप्रवेशिताः तदृशुर्देव सङ्काशम् वृद्धं दशरथं नृपं बद्धाञ्जलिपुटाः सर्वे दूता विगतसाध्वसाः राजानं प्रश्रितं वाक्यम् अब्रुवन् मधुराक्षरं मैथिलो जनको राजा साग्निहोत्र पुरस्कृतः मुहुर्मुहुर्मधुरया स्नेहसंरक्तया गिरा कुशलं चाव्ययं चैव सोपाध्याय पुरोहितं जनकस्त्वा महाराज पृच्छते स पुरस्सरं पृष्ट्वा कुशलमव्यग्रं वैदेहो मिथिलाधिपः
कौशिकानुमते वाक्यं भवन्तमिदमब्रवीत् पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का ममात्मजा राजानश्च कृतामर्षा निर्वीर्या विमुखीकृताः सेयं मम सुता राजन् विश्वामित्रपुरस्कृतैः यदृच्छया गतैराजन् निर्जिता तव पुत्रकैः तच्च रत्नं धनुर्दिव्यं मध्ये भग्नं महात्मना रामेण हि महाबाहो महत्याञ्जन संसदि अस्मै देया मया सीता वीर्यशुल्का महात्मने प्रतिज्ञां कर्तुमिच्छामि तदनुज्ञातुमर्हसि सचिव सोपाध्यायो महाराज सोपाध्यायो महाराज पुरोहितपुरस्कृतः पुरोहितपुरस्कृतः शीघ्रमागच्छ भद्रन्ते शीघ्रमागच्छ भद्रन्ते द्रष्टुमर्हसि राघवौ द्रष्टुमर्हसि राघवौ प्रतिज्ञा मम राजेन्द्र प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि निर्वर्तयितुमर्हसि पुत्रयोरुभयोरेव पुत्रयोरुभयोरेव प्रीतिं त्वमुपलप्स्यसे प्रीतिं त्वमुपलप्स्यसे एवं विदेहाधिपतिः एवं विदेहाधिपतिः मधुरं वाक्यमब्रवीत् मधुरं वाक्यमब्रवीत् विश्वामित्राभ्यनुज्ञातः विश्वामित्राभ्यनुज्ञातः शतानन्दमते स्थितः शतानन्दमते स्थितः दूतवाक्यं तु तच्छ्रुत्वा दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः राजा परमहर्षितः वसिष्ठं वामदेवं च वसिष्ठं वामदेवं च मन्त्रिणश्चैवमब्रवीत् मन्त्रिणश्चैवमब्रवीत् गुप्तः कुशिकपुत्रेण गुप्तः कुशिकपुत्रेण कौसल्यानन्दवर्धनः कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा लक्ष्मणेन सह भ्रात्रा विदेहेषु वसत्यसौ विदेहेषु वसत्यसौ दृष्टवीर्यस्तु काकुत्स्थः दृष्टवीर्यस्तु काकुत्स्थः जनकेन महात्मना जनकेन महात्मना सम्प्रदानं सुतायास्तु सम्प्रदानं सुतायास्तु राघवे कर्तुमिच्छति राघवे कर्तुमिच्छति यदि वो रोचते वृत्तम् यदि वो रोचते वृत्तं जनकस्य महात्मनः जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रम् पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः मा भूत्कालस्य पर्ययः मन्त्रिणो बाढमित्याहुः मन्त्रिणो बाढमित्यायुः इत्याहुः सह सर्वैर्महर्षिभिः सह सर्वैर्महर्षिभिः सुप्रीतश्चाब्रवीद् राजा सुप्रीतश्चाब्रवीद्राजा श्वो यात्रेति च मन्त्रिणः श्वो यात्रेति च मन्त्रिणः यात्रेति च मन्त्रिणस्तु नरेन्द्रस्य मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः रात्रिं परमसत्कृताः ऊषुः प्रमुदिताः सर्वे ऊषुः प्रमुदिताः सर्वे ऊषुः ऊषुः प्रमुदिताः सर्वे गुणैः सर्वैः समन्विताः गुणैः सर्वैः समन्विताः ॐ तत्सत् ॐ तत्सत्
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डेष्टषष्टितमः सर्गः। हरि ओम् तत्सत्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे You can say, okay, you can say बालकाण्डे अष्टषष्टितमः सर्गः. Let us do that. बालकाण्डे अष्टषष्टितमः सर्गः। हरि ओम् तत्सत्। सोपाध्यायो महाराज पुरोहितपुरस्कृतः शीघ्रमागच्छ भद्रन्ते द्रष्टुमर्हसि राघवौ प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि पुत्रयोरुभयोरेव प्रीतिं त्वमुपलप्स्यसे एवं विदेहाधिपतिः मधुरं वाक्यमब्रवीत् विश्वामित्राभ्यनुज्ञातः शतानन्दमते स्थितः दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः वसिष्ठं वामदेवं च मन्त्रिणश्चैवमब्रवीत् गुप्तः कुशिकपुत्रेण कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा विदेहेषु वसत्यसौ दृष्टवीर्यस्तु काकुत्स्थो जनकेन दृष्टवीर्यस्तु काकुत्स्थः जनकेन Kakus, not to say kakut, you have to say. दृष्टवीर्यस्तु काकुत्स्थः Kakus sound, no, kakut sound has to be here. दृष्टवीर्यस्तु काकुत्स्थः जनकेन महात्मना सम्प्रदानं सुतायास्तु राघवे कर्तुमिच्छति यदि वो रोचते वृत्तं जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः मन्त्रिणो बाढमित्याहुः सह सर्वैर्महर्षिभिः सुप्रीतश्चाब्रवीद्राजा श्वो यात्रेति च मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः ऊषुः प्रमुदिता सर्वे गुणैः सर्वैः समन्विताः। ॐ तत्सत्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टषष्टितमः सर्गः। हरि ओम् तत्सत्। Thank you, Sajid. Accompanied by a preceptor and placing the family priest at your head, O great king, come soon and be pleased to behold Sri Ram and Lakshman, the two scions of Prabhu. May God bless you. You ought to bring my pledge to completion, O King of Kings. In this way, you will witness the joyous mood of both your sons. Seconded by Vishwamitra and abiding by the advice of Shatananda, the ruler of the Videha territory, has addressed such sweet words to you. Supremely delighted to hear the aforesaid submission of the envoys of Janaka, King Dasharatha addressed the sages Vasishtha and Vamadeva as well as his counselors in the following words. Looked after by Vishwamitra, son of Kushika, Sri Ram, who enhances the joy of Kausalya, by his presence is sojourning at present in the kingdom of Videhas, along with his brother Lakshmana. The prowess of Sri Ram, the ornament of Kakutsa's race, has been witnessed by the high-souled Janaka, who accordingly desires to give away his daughter to Sri Rama, a jewel of Prabhu's race. If the family history and the mode of life of the high-souled Janaka commends itself to you, let us proceed at once to his capital Mithila, and let there be no loss of time. The councillors and all great seers said, Amen. And highly pleased, the king Dasharath too said,
to the councillors, "Let the journey be commenced tomorrow." Greatly delighted to hear the king's decision and highly honored by Dasharatha, all the councillors of King Janaka, who were richly endowed with all excellences befitting the king's counsellor, halted for the night at Ayodhya. Thus ends the Canto 68 in the Balakand of the glorious Ramayana of Valmiki, the work of a Rishi and the oldest epic. सोपाध्यायो महाराज पुरोहितपुरस्कृतः शीघ्रमागच्छ भद्रन्ते द्रष्टुमर्हसि राघवौ प्रतिज्ञां मम राजेन्द्र निवर्तयितुमर्हसि पुत्रयोरुभयोरेव प्रीतिं त्वमुपलप्स्यसे एवं विदेहाधिपतिः मधुरं वाक्यमब्रवीत् विश्वामित्राभ्यनुज्ञातः शतानन्दमते स्थितः दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः वसिष्ठं वामदेवं च मन्त्रिणश्चैवमब्रवीत् गुप्तः कुशिकपुत्रेण कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा विदेहेषु वसत्यसौ दृष्टवीर्यस्तु काकुत्स्थः जनकेन महात्मना सम्प्रदानं सुतायास्तु राघवे कर्तुमिच्छति यदि वो रोचते वृत्तं जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः मन्त्रिणो बाढमित्याहुः सह सर्वैर्महर्षिभिः सुप्रीतश्चाब्रवीद् राजा श्वो यात्रेति च मन्त्रिणः मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः ऊषुः प्रमुदिताः सर्वे गुणैः सर्वैः समन्विताः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डेष्टषष्टितमः सर्गः हरि ओम् तत्सत्. With this grace, we completed one sarga just like that. Let's go ahead with 69th Nikhilaju. ततो रात्र्यां व्यतीतायां सोपाध्यायः स बान्धवः राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत् अद्य सर्वे धनाध्यक्षाः धनमादाय पुष्कलम् व्रजन्त्वग्रे सुविहिताः नानारत्नसमन्विताः चतुरङ्गबलं चापि शीघ्रं निर्यातु सर्वशः ममाज्ञासमकालं च यानैयुग्यमनुत्तमम् वसिष्ठो वामदेवश्च जाबालीरथ कश्यपः मार्कण्डेयस्तु दीर्घायुः ऋषिः कात्यायनस्तथा एते द्विजाः प्रयान्त्वग्रे स्यन्दनै योजयस्व मे यथा कालात्ययो न स्यात् दूता हि त्वरयन्ति माम् वचनाच्च नरेन्द्रस्य सेना च चतुरङ्गिणी राजानवऋषिभिः सार्धम्
राजानमृषिभिः सार्धम् व्रजन्तं पृष्ठतोऽन्वयात् व्रजन्तं पृष्ठतोऽन्वयात् गत्वा चतुरहं मार्गम् गत्वा चतुरहं मार्गम् विदेहानभ्युपेयिवान् विदेहानभ्युपेयिवान् राजा च जनकः श्रीमान् राजा च जनकः श्रीमान् श्रुत्वा पूजामकल्पयत् श्रुत्वा पूजामकल्पयत् ततो राजानमासाद्य ततो राजानमासाद्य वृद्धं दशरथं नृपम् वृद्धं दशरथं नृपम् उदितो जनको राजा मुदितो जनको राजा प्रहर्षं परमय्ययौ प्रहर्षं परमय्ययौ उवाच वचनं श्रेष्ठः उवाच वचनौ श्रेष्ठः नरश्रेष्ठं मुदान्वितम् नरश्रेष्ठं मुदान्वितम् स्वागतं ते नरश्रेष्ठ स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव दिष्ट्या प्राप्तोऽसि राघव ततो रात्र्यां व्यतीतायां सोपाध्यायः स बान्धवः राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत् अद्य सर्वे धनाध्यक्षाः धनमादाय पुष्कलं व्रजन्त्वग्रे सुविताः व्रजन्त्वग्रे सुविताः नानारत्नसमन्विताः चतुरङ्गबलं चापि शीघ्रं निर्यातु सर्वशः ममाज्ञासमकालं च ज्ञाने युग्यमनुत्तमम् वसिष्ठो वामदेवश्च जाबाली रथकश्यपः मार्कण्डेयस्तु दीर्घायुः ऋषिः कात्यायनन् Not, it is not ksha. ऋषिः कात्या ऋषिः कात्यायनस्तथा एते द्विजाः प्रयान्त्वग्रे त्यन्दनै योजनस्व मे यथा कालात्ययो न स्यात् दूता हि त्वरयन्ति माम् वचनाच्च नरेन्द्रस्य तेना च चतुरङ्गिणी राजानमृषिभिः सार्धम् व्रजन्तं पृष्ठतोऽन्वयात् गत्वा चतुरहं मार्गं विदेहानभ्युपेयिवान् राजा च जनकः श्रीमान् श्रुत्वा पूजामकल्पयत् ततो राजानमासाद्य वृद्धं दशरथं नृपं मुदितो जनको राजा प्रहर्षं परमय्ययौ उवाच वचनं श्रेष्ठः नरश्रेष्ठं मुदान्वितं स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव. So then what happens? Then on the night being over, King Dasharatha, who was closeted with his preceptor and relations, joyously summoned and addressed Sumantra, his favorite and trusted minister, as follows. Taking with them abundant riches and richly provided with various kinds of precious stones and duly protected by armed guards, let all treasury officers proceed ahead today. Let the army consisting of all its four limbs, that is, horses, chariots, elephants, and infantry, sally forth as soon as they receive my order, as also the whole lot of palanquins, etc., as well as other conveyances, chariots, etc., superbly appointed. Let these Brahmanas, Vasishtha, and Vamadeva as well as Jabali, Kashyapa, as also long live Markandeya and sage Katyayana go ahead in palanquins or chariots, and also get ready my chariot so that there may be no delay, since the envoys are urging me to make haste. In pursuance of the royal command, the army consisting of all its four limbs marched close behind the king himself, driving along with the sages, each in his own conveyance. Driving along the roads for 4 days, he entered the territory of Videhas.
The moment the glorious King Janaka heard of Dasharatha's advent, he set about preparing for his reception. Then, approaching the aged King Dasharatha, a protector of men, King Janaka, already full of joy, experienced supreme felicity. The extremely noble Janaka submitted as follows to the delighted Dasharatha, the foremost among them. Welcome is your advent to my capital, O jewel among them. It is through my good luck that you have come, O son of Raghu. ततो रात्र्यां व्यतीतायां सोपाध्यायः स बान्धवः राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत् अद्य सर्वे धनाध्यक्षाः धनमादाय पुष्कलम् व्रजन्त्वग्रे सुविहिताः नानारत्नसमन्विताः चतुरङ्गबलं चापि शीघ्रं निर्यातु सर्वशः ममाज्ञासमकालं च यानं युग्ममनुत्तमम् वसिष्ठो वामदेवश्च जाबालीरथ कश्यपः मार्कण्डेयस्तु दीर्घायुः ऋषिः कात्यायनस्तथा एते द्विजाः प्रयान्त्वग्रे स्यन्दनं योजयस्व मे यथा कालात्ययो न स्यात् दूता हि त्वरयन्ति मां वचनाच्च नरेन्द्रस्य सेना च चतुरङ्गिणी राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतोऽन्वयात् गत्वा चतुरहं मार्गं विदेहानभ्युपेयिवान् राजान जनकः श्रीमान् श्रुत्वा पूजामकल्पयत् ततो राजानमासाद्य वृद्धं दशरथं नृपम् उदितो जनको राजा प्रहर्षं परमं ययौ उवाच वचनं श्रेष्ठः नरश्रेष्ठं मुदान्वितं स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव लक्ष्मी पुत्रयोरुभयोः प्रीतिम् पुत्रयोरुभयोः प्रीतिम् लप्स्यसे वीर्यनिर्जिताम् लप्स्यसे वीर्यनिर्जिताम् दिष्ट्या प्राप्तो महातेजाः दिष्ट्या प्राप्तो महातेजाः वसिष्ठो भगवान् ऋषिः वसिष्ठो भगवान् ऋषिः सह सर्वैर्द्विजश्रेष्ठैः सह सर्वैर्द्विजश्रेष्ठैः देवैरिव शतक्रतुः देवैरिव शतक्रतुः दिष्ट्या मे निर्जिता विघ्नाः दिष्ट्या मे निर्जिता विघ्नाः दिष्ट्या मे पूजितं कुलम् दिष्ट्या मे पूजितं कुलम् राघवैः सह सम्बन्धात् राघवैः सह सम्बन्धात् वीर्यश्रेष्ठैर्महाबलैः वीर्यश्रेष्ठैर्महात्मभिः ओके श्वः प्रभाते नरेन्द्रत्वम् श्वः प्रभाते नरेन्द्रेन्द्र संवर्तयितुमर्हसि निर्वर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठ यज्ञस्यान्ते नरश्रेष्ठ विवाहं ऋषिसत्तमैः विवाहं ऋषिसम्मतम् तस्य तद्वचनं श्रुत्वा तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिम् प्रत्युवाच महीपतिम् प्रतिग्रहो दातृवशः प्रतिग्रहो दातृवशः श्रुतमेतन्मया पुरा श्रुतमेतन्मया पुरा यथा वक्ष्यसि धर्मज्ञ यथा वक्ष्यसि धर्मज्ञ तत्करिष्यामहे वयम् तत्करिष्यामहे वयम् तद्धर्मिष्ठं यशस्यं च
धर्मिष्ठं च यशस्यं च वचनं सत्यवादिनः वचनौ सत्यवादिनः श्रुत्वा विदेहाधिपतिः श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः परं विस्मयमागतः ततः सर्वे मुनिगणाः ततः सर्वे मुनिगणाः परस्परसमागमे परस्परसमागमे हर्षेण महता युक्ताः हर्षेण महता युक्ताः तां रात्रिमवसन् सुखम् तान्निशामवसन् सुखम् अथ रामो महातेजाः अथ रामो महातेजाः लक्ष्मणेन समय्ययौ लक्ष्मणेन समय्ययौ विश्वामित्रं पुरस्कृत्य विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन् पितुः पादावुपस्पृशन् राजा च राघवौ पुत्रौ राजा च राघवौ पुत्रौ निशाम्य परिहर्षितः निशाम्य परिहर्षितः उवास परमप्रीतः उवाच परमप्रीतः उवाच यु हेव् च नाट् स उवास परमप्रीतः जनकेनाभिपूजितः जनकेन सुपूजितः जनकोऽपि महातेजाः जनकोऽपि महातेजाः क्रियाधर्मेण तत्त्ववित् क्रियान् धर्मेण तत्त्ववित् यु हेव् अनुस्वार क्रियां क्रियां नो देयर इज नो अनुस्वार वे यज्ञस्य च सुताभ्यां च यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः कृत्वा रात्रिमुवासः ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे एकोनसप्ततितमः सर्गः हरि ओम् तत्सत् वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनसप्ततितमः सर्गः हरि ओम् तत्सत् पुत्रयोरुभयोः प्रीतिं लप्स्यसे वीर्यनिर्जितां दृष्ट्वा प्राप्तो महातेजाः वसिष्ठो भगवान् ऋषिः सह सर्वैर्द्विजश्रेष्ठैः देवैरिव शतक्रतुः दिष्ट्या मे निर्जिता विघ्नाः दिष्ट्या मे पूजितं कुलं राघवैः सह सम्बन्धात् वीर्यश्रेष्ठैर्महात्मभिः श्वः प्रभाते नरेन्द्रेन्द्र निर्वर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठ विवाहं ऋषिसत्तमम् तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिं प्रतिग्रहो दातृवशः श्रुतमेतन्मया पुरा यथा वक्ष्यसि धर्मज्ञ तत्करिष्यामहे वयं धर्मिष्ठं च यशस्यं च वचनं सत्यवादिनः श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः ततः सर्वे मुनिगणाः परस्परसमागमे हर्षेण महता युक्ताः तान्निशामवसन् सुखम् अथ रामो महातेजाः लक्ष्मणेन समय्ययौ विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन् राजा च राघवौ पुत्रौ निशाम्य परिहर्षितः
उवास परमप्रीतः जनकेन सुपूजितः जनकोऽपि महातेजाः क्रियान् धर्मेण तत्त्ववित् यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनसप्ततितमः सर्गः। हरि ओम् तत्सत्। You will witness here the joyous mood of both your sons, Sri Rama and Lakshmana, acquired through personal prowess. It is through my good fortune again that the highly glorious and exceedingly powerful sage Vasishtha has come along with all the jewels among Brahmanas, even as Indra, who attained the rulership of gods by virtue of his having performed full 100 horse sacrifices in his past life, would in the company of gods. Fortunately enough, all obstacles that stood in the way of Sita's marriage have been thoroughly overcome, and luckily for me, my race has been exalted through matrimonial alliance with the very mighty Seons of Raghu, distinguished for their valor. The following morning, at the conclusion of the sacrifice, O ruler of men, you ought to celebrate the wedding with the help of the foremost of sages, O jewel among men. Hearing the aforesaid submission of Janaka in the midst of rishis, Dasharatha, the paramount ruler of the men, the foremost of those who know how to speak, replied as follows to King Janaka. The execution of a gift depends on the donor. This has been heard by me in the past. We shall do as you will bid us do, O knower of what is right, Janaka. The ruler of the territory of the Videhas was filled with great astonishment to hear that most pious reply of the truthful monarch, which was conducive to glory. Filled with great delight at their meeting with one another, all the host of sages assembled there, thereupon spent that night happily. Placing Vishwamitra at his head, the highly glorious Sri Ram with Lakshmana then proceeded to touch the feet of his father. Greatly delighted to behold his two sons, the ornaments of the Raghu's face, and honored in every way by Janaka, King Dasharatha retired for the night full of great joy. Having concluded with piety the rites connected with the sacrifice which was being performed by him, as well as those positively conducive to the good of his two daughters, Sita and Urmila, who are now going to be married, Janaka, a knower of the truth, retired for the night, so the tradition goes. Thus ends Canto 69 in Balakand of the glorious Ramayana of Valmiki, the work of a Rishi and the old aesthetic. पुत्रयोरुभयोः प्रीतिं लप्स्यसे वीर्यनिर्जितां दृष्ट्या प्राप्तो महातेजाः वसिष्ठो भगवान् ऋषिः सह सर्वैर्द्विजश्रेष्ठैः देवैरिव शतक्रतुः दृष्ट्या मे निर्जिता विघ्नाः दृष्ट्या मे पूजितं कुलं राघवैः सह सम्बन्धात् वीर्यश्रेष्ठैर्महाबलैः श्वः प्रभाते नरेन्द्रत्वम् संवर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठ विवाहं ऋषिसत्तमैः तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिं प्रतिग्रहो दातृवशः श्रुतमेतन्मया पुरा यथा वक्षसि धर्मज्ञ तत्करिष्यामहे वयम् धर्मिष्ठं यशस्यं च वचनं सत्यवादिनः श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः ततः सर्वे मुनिगणाः परस्परसमागमे हर्षेण महता युक्ताः तां रात्रिमवसन् सुखं रामो महातेजाः लक्ष्मणेन समय्ययौ विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन् राजा च राघवौ पुत्रौ निशाम्य परिहर्षितः उवास परमप्रीतः जनकेनाभिपूजितः जनकोऽपि महातेजाः क्रियाधर्मेण तत्त्ववित् यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः
ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 59तमः सर्गः। हरि ओम् तत्सत्। We have some time left. We won't finish the next chapter, but we will continue because that chapter is anyways little longer. Okay, Lataji. 70th. We are nearing to finish Balakanda. Another 7 chapters to go after this. Tatah prabhate janakah ततः प्रभाते जनकः कृतकर्मा महर्षिभिः कृतकर्मा महर्षिभिः वाच वाक्यं वाक्यज्ञः उवाच वाक्यं वाक्यज्ञः कृतकर्मा महर्षिभिः. No, Shatanandam Purohitam. Isn't that after that? We are in Sorry, the second line. I read the second pada actually. Shatanandam purohitam Shatanandam Purohitam bhata mama mahatejaha Bhrata Mama Mahatejaha वीर्यवानति धार्मिकः Viryavannati Dharmikaha कुशध्वज इति ख्यातः Kushadhvaja iti khyataha पुरीमध्यवसच्छुभाम् Puri Madhyavasachubham वार्याफलकपर्यन्ताम् Varya Phalakaparyantam पिबन्निक्षुमतीम् नदीम् Pibannikshumati Nadim साङ्काश्याम् पुण्यसङ्काशाम् Sankashyam Punya Sankasham विमानमिव पुष्पकम् Vimanamiva Pushpakam तमहं द्रष्टुमिच्छामि Tamahandrashtumichhami यज्ञगोप्ता समे मतः Yajna Same Mataha प्रीतिं सोऽपि महातेजाः Pritim Sopi Mahatejaha इमां भोक्ता मया सह Imam Bhokta Maya Saha एवमुक्ते तु वचने Eva Mukte Tu Vachane शतानन्दस्य सन्निधौ Shatanandasya Sannidhau आगताः केचिदव्यग्राः Agatah Kechidavyagraha जनकस्तान् समादिशत् Janakastan Samadishat शासनात् तु नरेन्द्रस्य Shasanatu Narendrasya प्रययुः शीघ्रवाजिभिः Prayayushighravajibihi समानेतुं नरव्याघ्रम् Samanetunnaravyagram विष्णुमिन्द्राज्ञया यथा Vishnumindrajnaya yatha साङ्काश्यान्ते समागम्य Sankashyante samagamya ददृशुश्च कुशध्वजम् Dadrushuscha kushadhvajam न्यवेदयन् यथा वृत्तम् Nyavedayan yatha vrittam जनकस्य च चिन्तितम् Janakasya cha chintitam तद्वृत्तं नृपतिः श्रुत्वा Tadvrittan nripati shrutva दूतश्रेष्ठैर्महाजवैः दूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आज्ञया तु नरेन्द्रस्य आजगामकुशध्वजः आजगामकुशध्वजः ततः प्रभाते जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं
भ्राता मम महातेजाः वीर्यवानति धार्मिकः कुशध्वज इति ख्यातः पुरीमध्यवसच्छुभां वार्याफलकपर्यन्तां पिबन्निक्षुमतीं नदीं साङ्काश्यां पुण्यसङ्काशां विमानमिव पुष्पकं तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समे मतः प्रीतिं सोऽपि महातेजाः इमां भोक्ता मया सह एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिदव्यग्राः जनकस्तान् समादिशत् शासनात् तु नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा साङ्काश्यान्ते समागम्य ददृशुश्च कुशध्वजं न्यवेदयन् यथा वृत्तं जनकस्य च चिन्तितं तद्वृतं नृपतिः श्रुत्वा तद्वृत्तं नृपतिः श्रुत्वा दूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आजगाम कुशध्वजः. Thank you, Mataji. Having gone through the concluding rites connected with the sacrifice undertaken by him with the help of eminent rishis, the following morning, Janaka, who knew how to articulate, spoke to his family priest, Shatananda, as follows. My highly glorious, valiant, and extremely pious younger brother, known by the name of Kushadhvaja, has taken up his abode in the blessed city of Sankashya, vying with heaven, the reward of virtue, and extensive as the aerial car Pushpaka belonging to Kubera, the lord of riches, nay, whose boundaries are marked out by a defensive wall mounted by engines and drinks the water of the river Ikshumati. He is the guardian of my sacrifice, inasmuch as it is he who procured materials for the sacrifice, though living in Sankasha. Hence, I long to see him. That highly glorious brother of mine, too, will share with me this delight of witnessing the wedding of my two daughters. When these words were uttered by Janaka in the presence of Shatananda, some level-headed messengers turned up, and Janaka duly instructed them, like Indra's men, proceeding under his orders, to bring his younger brother Upendra, or the divine dog. They rode at the king's command on swift horses to bring Kushadhvaja, a tiger among men. Reaching Sankasha, they met Kushadhvaja and correctly made known to him the tidings at Mithila, as well as what was contemplated by Janaka. Hearing the story of Janaka, as told by the foremost of his envoys, who were very swift-footed, Kushadhvaja turned up immediately in obedience to the king's command. ततः प्रभाते जनकः कृतकर्मा महर्षिभिः उवाच वाक्यं वाक्यज्ञः शतानन्दं पुरोहितं भ्राता मम महातेजाः वीर्यवानति धार्मिकः कुशध्वज इति ख्यातः पुरीमध्यवसच्छुभां वार्याफलकपर्यन्तां पिबन्निक्षुमतीं नदीं साङ्काश्यां पुण्यसङ्काशां विमानमिव पुष्पकं तमहं द्रष्टुमिच्छामि यज्ञगोप्ता समे मतः प्रीतिं सोऽपि महातेजाः इमां भोक्ता मया सह एवमुक्ते तु वचने शतानन्दस्य सन्निधौ आगताः केचिदव्यग्राः जनकस्तान् समादिशत् शासनात् तु नरेन्द्रस्य प्रययुः शीघ्रवाजिभिः समानेतुं नरव्याघ्रं विष्णुमिन्द्राज्ञया यथा साङ्काश्यां ते समागम्य ददृशुश्च कुशध्वजं न्यवेदयन् यथा वृत्तं जनकस्य च चिन्तितं
तद्वृत्तं नृपतिः श्रुत्वा दूतश्रेष्ठैर्महाजवैः आज्ञया तु नरेन्द्रस्य आजगाम कुशध्वजः. I think we'll pause over here. Time is anyways up for the day with also. It will be good. We have completed 2 sargas and 8. Next week we'll complete this sarga. We'll enter into the next. And let's inch towards completing our first kanda. Then when we enter into Ayodhya Kanda, it's going to be a very long journey because this itself was 77. That is more than 100. So, but Ayodhya story, yes. And nothing. I thought we are no. It's okay. We'll just continue like this. Let's say next week. If anybody is able to do any extra session for this, any other day for Ramayana. As of now, Monday and Tuesday, we don't have any. Saturday also we have no classes, Varsha. Saturday my morning, which is your night. I don't know if you have Saturday, other. I don't know. We used to have the morning Vishnu Sahasranamam class, no? We've paused, I mean, not class, but chanting. So there is all the my Saturday morning. I know nights, your evenings are the convenient ones. That is option. Yeah. I just wanted to add one thing before you ended. In the previous chapter 69 in my book, there was a very beautiful sentence there for the verse number, I think, let me just see my glasses. Verse number where he's talking about giving the Kanyadanam. It says, when I do the Data's hand is on above, and when Mahavishnu's hand is below, what more can I ask for? Just like how Bali Chakravarti's hand was above and the Vamana Bhagavan's hand is below. There is a very, Potana is one of the very big poet in Telugu. He wrote Potana Mahabhagavatam. He had written some. So there are some very sweet sentences here which describe that beauty of, having the Data's hand above the Grihitas. So very nicely it is written in there. I thought I just wanted to bring that comparison here. Yes, so please read that. 14, and this is the verse number 14, where he says, Pratigraho datruvashah shrutame tanmaya pura yatha vakshasi dharmagya tatkarishyamahe vayam. So in the Telugu, what it says is, Danama swikarinchuta tata nirnayamupai adharapadi, meaning that when I'm the one who's receiving, the decision is on the hands of the person who is giving the danam, right? And in that, at the bottom, he says, Adin Shri Pati Koppupai Nutana Maryadan Jandu Karambu Krindagula Meedai Na Karambuta Melgade. It is so beautifully written. I've never actually enjoyed Telugu so much. It just Shripati Koppupai in mother hands. In the head of the Shri, this one, Nutana Maryadan Jandu. So, like as a Maryada, like a respectful. Krinda Guta, your head is actually below my hand. How much of I don't know how else to say, how much beauty it is for me is what he writes here. Referring to Srinatha Mahavishnu, hand being below, Mahadata Bali Chakravarti's hand being above, and he's referring that to this Janaka Maharaja's giving the danam to Sri Rama of his daughter. You know how they do the Yes. So that's what he's thinking. Yes, Kanyadana, exactly. So I thought it was so beautiful. As you were reading, I was kind of following in Telugu here. My dad has given this Telugu book. So they just thought it was beautiful. Beautiful, very beautiful. Thank you for bringing out this. So nice, so good. Good. So let's inch towards completing our first kanda. Okay, let's end today's session. Meet next Sunday. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om.
Shri Sita Ramachandra Arpanamastu. Everyone, thank you for joining. Thank you. Thank you, Ashaji. Hari Om. Thank you. Shri Gurubhyo Namaha.